Please like, share, and comment. Like to show your support. Comment below. We would love to hear your thoughts. Share this video with friends who might enjoy it too. Subscribe and turn on notifications so you never miss an update. Your support means a lot for us. Thank you. इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधिः तिवारी। अथ वार्ताः। भारतेन स्वदैशिक रक्षोत्पादने साम्प्रतं यावत् सर्वाधिका वृद्धिः अधिगता। मेक इन इण्डिया इत्येतस्य उपक्रमस्य अनन्तरं 23-24-2020 रक्षोत्पादनस्य दत्तांशः 27,000,000 यावत् सम्प्राप्तः। रक्षामन्त्रालयेन निगदितं यत् कदापि वैदेशिकापूर्तिकर्तृष् निर्भरोऽयं देशः अधुना स्वदेशगत विनिर्माणे उदीयमानत्वेन शक्तित्वेन अग्रे आयाति, यो हि स्वदैशिक क्षमतानां माध्यमेन स्वसैन्यशक्तिं प्रवर्धयति। केन्द्रीय स्वास्थ्य मन्त्री जेपी नड्डा उद्घोषितवान् यत् तीव्रतर क्षयरोगोन्मूलनाभियानस्य अधुना देशस्य सर्वेषु जनपदेषु विस्तारं भविष्यति। इतः पूर्वम् एतत् अभियानं 55,400 यावत् चितेषु उच्चप्राथमिकतायुतेषु जनपदेषु प्रचालितम् आसीत्। ह्यः नवदिल्ल्यां विश्व क्षयरोग दिवसम् अवलम्ब्य एकं शिखर सम्मेलनं सम्बोधयन् श्री नड्डा प्रावोचत् यत् शतदिवसानां तीव्रतर क्षयरोग मुक्त भारताभियानावधौ भूयोऽपि 13 कोटि संख्यकानां जनानां क्षयरोगाय परीक्षणं जातम्, अपि च 7 लक्षाधिकानि नवीनानि प्रकरणानि ज्ञातानि। अस्माकं वार्ताहरः सूचितवान् यत् 1,50,00,000 कोटि जनाः प्रधानमन्त्री टीबी मुक्त भारताभियानस्य अन्तर्गतं चिकित्सा सौविध्यं प्राप्नुवन्ति। प्रधानमन्त्री नरेन्द्र मोदी अस्य मासस्य 30 दिनांके स्वीये मन की बात इत्येतस्मिन् कार्यक्रमे देशवासिभिः साकं विचारविनिमयं करिष्यति। मन की बात इत्येतस्य मासिक कार्यक्रमस्य इदं 20,100तमं संस्करणं भविष्यति। जनाः निज विचारान् अस्य मासस्य 28 दिनांकपर्यन्तं माइगोव नरेन्द्र मोदी चलदूरभाषीय तन्त्रांशयोः प्रेषयितुं शक्नुवन्ति। अस्य कार्यक्रमस्य प्रसारणम् आकाशवाणी दूरदर्शनयोः सर्वाभिः वाहिनीभिः भविष्यति। अत्रावसरे प्रधानमन्त्री नरेन्द्र मोदी एकस्मिन् सामाजिकान्तर्जालीय सन्देशपटले मन की बात इत्येतस्मै कार्यक्रमाय हर्षं प्रकटितवान्। कर्णाटक संभागस्य 87,990 भारतीय प्रशासनिक सेवाधिकारी अजय सेठः ह्यः नूतनत्वेन वित्त सचिवत्वेन नियुक्तो जातः। श्री सेठः वर्तमान समये वित्त मन्त्रालये आर्थिक विषयाणां विभागस्य सचिवो वर्तते। कार्मिक मन्त्रालयद्वारा प्रसारिते आधिकारिकादेशे कथितं यत् मन्त्रिमण्डलस्य नियुक्त समित्या श्री सेठः वित्त सचिव पदाय स्वसहमतिः प्रकटिता। परम्परानुसारेण केन्द्रीय वित्त मन्त्रालये वरिष्ठतमः सचिवः एव वित्त सचिवत्वेन नियुक्तो भवतीति। नेपाल देशे ह्यः दैलेख क्षेत्रस्य दुल्लु नगरपालिकायां श्री नेपाल राष्ट्रिय माध्यमिक विद्यालयस्य बहुद्देशीय भवनस्य निर्माणस्य शिलान्यासः संस्थापितः। भारत प्रशासनस्य आर्थिक साहाय्येन 39 मिलियन नेपाली रूप्यकाणां परियोजनायाः व्ययेन अस्य विद्यालयस्य भवनस्य निर्माणं क्रियते। नेपालदेशे स्थितेन भारतीय दूतावासेन विज्ञापितं यत् इदं भवनं भारत प्रशासनस्य नेपाल भारत विकास सहयोगानुदानेन निर्मीयते। वर्तमानस्य गजाद्वन्द्वस्य उद्विग्नतां न्यूनीकर्तुं प्रयतमानः इजिप्ट देशः इस्राएल हमासयोः मध्ये युद्धविरामस्य पुनः स्थापनं लक्ष्यीकृत्य नूतनं प्रस्तावम् उत्थापितवान् इति प्रतिवेदनानि सूचयन्ति। इजिप्शियन योजना बन्धकमुक्तेः सम्भाव्य निष्कासनस्य च चरणबद्धोपायं प्रवर्तयति, येन हमास समूहः प्रतिसप्ताहं 5 इस्राएल देशीय बन्धकान् विमोचयति इति सूच्यते।
इण्डियन प्रीमियर लीग इत्येतस्यां क्रिकेट स्पर्धा मालिकायां ह्यः रात्रौ विशाखापत्तनमस्य वाईएस राजशेखर क्रिकेट क्रीडाङ्गणे डेल्ही कैपिटल्स दलेन लखनऊ सुपर जायंट्स दलं 1-0 पराजितम्। इति वार्ताः।